ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहमस्मि राजकुमारमिश्रः। अहं भवतां समेषां पुरस्तात् काव्यप्रकाशस्य द्वितीयोल्लासस्य तत्र अभिधालक्षणा प्रसङ्गम् उपस्थापयामि। सर्वप्रथमम् इतः पूर्ववर्तिनि पाठे भवन्तः वाचकस्य लक्षणं ज्ञातवन्तः। साक्षात् संकेतितं योऽर्थम् अभिधत्ते सः वाचक इत्यत्र संकेतितम् इति यत् पदं वर्तते, संकेतग्रहेण यः प्राप्तः शब्दस्य अर्थः वर्तते, तम् अर्थं यः शब्दः प्रतिपादयति सः वाचकः वर्तते। तर्हि अयं संकेतग्रहः कथं भवति, येन अस्य शब्दस्य अस्मिन् अर्थे प्रवृत्तिः भवेत् इति धिया मम्मटः तावत् संकेतग्रहोपायान् निर्दिशति। तत्र संकेतग्रहप्रायेण व्यवहारेण प्रवर्तते। आवापोद्वात् क्रिया तावत् व्यवहारभूते संकेतग्रहे भवति। इदानीं जात्यादिः यद् मतं वर्तते तस्य मतस्य अध्ययनं प्रवर्तमानेन अनेन पाठेन करिष्यन्ति। तदनु वाचकशब्दः यः वर्तते तस्य वाचकशब्दस्य बोधः कया शक्त्या जायते इत्यस्यपि ज्ञानं भवन्तः प्राप्स्यन्ति प्रस्तूयमानेन अनेन पाठेन। तदनु शब्दस्य यः द्वितीयः प्रकारः वर्तते लाक्षणिकः, यतोहि भवन्तः पूर्वमेव ज्ञातवन्तः यत् शब्दाः त्रिविधाः, वाचकः, लाक्षणिकः, व्यञ्जकश्च इति रूपेण। वाचकः शब्दः समाप्तः, लाक्षणिकः शब्दः यः वर्तते तस्यापि स्वरूपं भवन्तः अभिधाशक्तिं ज्ञात्वा ज्ञास्यन्ति। अतः भवन्तः तावत् सर्वप्रथमं जातिरेव वा इत्यनेन व्यञ्जितं मीमांसक यत् मतं वर्तते तस्य परिचयं भवन्तः कुर्वन्तु। संकेतितश्चतुर्भेदो जात्यादिर्जातिरेव वा इत्यस्मिन् कारिकांशे संकेतितार्थविषये प्रथमः जात्यादिः, द्वितीयः जातिरेव वा इति पक्षः दर्शितो वर्तते। एतयोः जात्यादि वैयाकरणानां तथा तदनुगामिनाम् आलङ्कारिकाणां च मतं वर्तते। जातिरेव इत्यपरः पक्षो मीमांसकानां च वर्तते। जात्यादि रूप प्रथमपक्षानुसारं जातिगुणक्रियायदृच्छारूपेषु वस्तुनः व्यक्तिर्वा उपाधिभूतेषु धर्मेषु संकेतग्रहो जायते। एतस्य पक्षस्य आधारः महाभाष्यकारवचनं चतुष्टयी शब्दानां प्रवृत्तिः इत्यस्ति। अतो ग्रन्थकारेण तत्र मम्मटेन एतत् प्रमाणमुद्धृत्य जातिगुणक्रियायदृच्छा शब्दस्य कस्यापि प्रवृत्तनिमित्तम् इति उपपादितम्। इदानीं जातिरेव वा इति मीमांसकमतवर्णनम् अवशिष्यते। आचार्य मम्मटः काव्यप्रकाशे मीमांसकमतम् इत्थम् उपवर्णयति। हिम पयः संख्याद्याश्रयेषु परमार्थतो भिन्नेषु शुक्लादिषु यद्वशेन शुक्लः शुक्लः इत्यभिन्नाभिधान प्रत्योत्पत्तिः तत्शुक्लत्वादि सामान्यं गुणतण्डुलादि पाकादिषु एवमेव पाकत्वादि बालवृद्ध सुकादि उदीरितेषु डित्थादि शब्देषु च प्रतिक्षणं विद्यमानेषु डित्थाद्यर्थेषु वा डित्थत्वादि अस्तीति सर्वेषां शब्दानां जातिरेव प्रवृत्तिनिमित्तम् इत्यन्ये मीमांसकानां मतं यत् जात्यादि अर्थात एतेषां चतुर्णां जाति गुणक्रियायदृच्छानां स्थाने केवलं जातौ एव शब्दस्य शक्तिः किं वा संकेतग्रहो भवति। अर्थात केवलं जातिरेव शब्दस्य प्रवृत्तिनिमित्तं जातिशब्द इव गुणक्रियायदृच्छानामपि शब्दानां जातौ एव संकेतः समुचितः एकाकार प्रतीतेः यत् कारणं तत् सामान्यपदेन उताहो जातिपदेन विदिश्यते। गुणक्रियायदृच्छानां शब्दानां जातित्वं भवितुमर्हति। एतदर्थं मम्मटो वक्ति हिमपयः संख्याद्याश्रयेषु परमार्थतो भिन्नेषु शुक्लादिषु यद्वशेन शुक्लः शुक्ल इत्यभिन्नाभिधान प्रत्योत्पत्तिः तत्शुक्लत्वादि सामान्यम्। अर्थात हिमपयः संख्यादयाः आश्रयाः येषां ते हिमपयः संख्याद्याश्रयाः तेषु पयो दुग्धम भिन्नेषु शुक्लादिषु अर्थात इदं शुक्लतमम् इत्याकार प्रतीतिः न चेयं प्रतीतिः भ्रांतिः बाधाभावात्। शुक्लादिषु गुणेषु अभिधानं शब्द व्यवहारः प्रत्ययो ज्ञानम् अभिन्नौ एकाकारौ यौ अभिधान प्रत्ययौ तयोः उत्पत्तिः इत्यर्थः।
केचन आचार्याः इदमेव अभिन्नाभिधान प्रत्युत्पत्तिः पदम् अभिन्नम एकम यद अभिधानम शब्दस्तेन या ज्ञानोत्पत्तिः इति रूपेण व्युत्पादयन्ति तत् शुक्लत्वादि सामान्यम सामान्यम नाम जाति इत्यर्थः। कथनस्य तात्पर्यमिदं यद गुणक्रिया यदृच्छानामपि शब्दानां जातित्वं सम्पद्यते अतः जातौ एव संकेतग्रहः भवेत् यतो हि परमार्थतः भिन्नेषु इदं शुक्लम इदं शुक्लतरम इदं शुक्लतमम इति रूपेण स्थितेषु शुक्लादिषु यद्वशेन यत्कारेण अभिधान प्रत्युत्पत्तिः अभिन्न शब्द व्यवहार ज्ञानोत्पत्तिः तत् शुक्लत्वादि सामान्यम अर्थात जाति। अयमेव आशयः इतोपि सरलीकृत्य प्रकटीक्रियते अर्थात हिमस्य यत् शुक्लरूपं शंखस्य च यत् शुक्लरूपं पयसश्च यत् शुक्लरूपं तत् परस्परं भिन्नं भिन्नं भवति। किमपि वस्तु शुक्लं किमपि शुक्लतरं किमपि च शुक्लतमं भवति इति प्रायः दृश्यते एव। तथापि तस्मिन् परस्परं भिन्ने सत्यपि शुक्लरूपे यत् कारणेन शुक्लः शुक्ल इत्यभिन्नाभिधान प्रत्युत्पत्तिः अभिन्न नाम्ना एकैनैव नाम्ना व्यपदिश्यते तत् शुक्लत्वादि सामान्यम जातिरेव सामान्यम इत्यपरः। अतः जातौ अर्थात सामान्ये एव संकेतग्रह एवमेव गुड़तंडुलादि पदार्थानां पाकेषु वर्तमानं पाकत्वादि सामान्यम अर्थात गुणस्य पचनं भिन्नं भवति तच्च पचनं पाकः इति नाम्ना ज्ञायते। तण्डुलस्य पचनं भिन्नं भवति तदपि पाक इति नाम्ना व्यपदिश्यते। इट्टिकायाः पचनं भिन्नं भवति किन्तु तदपि पाक नाम्ना व्यपदिश्यते। अर्थात परस्परं भिन्ने सत्यपि पचने यद्वशेन पाकः पाकः कथ्यते तत् पाकत्वादि सामान्यम अर्थात जातिरेव। अतः जातौ एव संकेतः न च व्यक्तेः उपाधिषु इति भावः। एवमेव डित्थादिपदेषु बालक सुख वृद्ध द्वारोच्चारणेन स्वरभेदेन भिन्नेषु सत्स्वपि यद्वशेन डित्थ डित्थ व्यपदिश्यते तद्डित्थत्वादि सामान्यम अर्थात जातिः। अतः जातौ एव संकेतग्रहो न्यायः न च व्यक्तेः तदुपाधिषु इति भावः। अनेन मीमांसक मतेन सिद्ध्यति यत् मीमांसकाः व्यक्तेः उपाधिषु गौ शुक्लश्चलो डित्थ इत्याकारकेषु संकेतग्रहं न स्वीकुर्वन्ति ते सर्वत्र जातिमेव स्वीकुर्वन्ति। महाभाष्यकार मते यत् गौ पद वाच्य व्यक्तौ संकेतग्रह मन्यते मीमांसका तत्स्थाने शुक्लत्वादि सामान्यं योजयन्ति। एवमेव महाभाष्यकारः यं यदृच्छात्मकं विभागं मनुते तत्रापि मीमांसकाः डित्थस्थाने डित्थत्व सामान्यं स्वीकुर्वन्ति इत्याशयः। इत्थं संकेतितश्चतुर्भेदो जात्यादिर्जातिरेव वा इति कारिकास्थ जात्यादिः पदेन वैयाकरणमतं जातिरेव वा इत्यनेन च मीमांसकमतं मम्मटाचार्यः पर्यालोचयति। तदनन्तरम् आचार्य मम्मटः क्रमशः नैयायिकमतं बौद्धमतं च उल्लिखति। तदवान् अपोहो वा शब्दार्थः कैश्चित् उक्तः इति ग्रंथ गौरव भयात् प्रकृतानुपयोगित्वाच्च न दर्शितम्। मम्मटः एतयोः नैयायिक बौद्धयोः मतयोः नाम्ना संकीर्तनं तु करोति किन्तु तयोः व्याख्यानं स्वमतेन विरुद्धत्वात् न करोति। तथापि भवतां ज्ञानवर्धनाय संक्षिप्त रूपेण तदपि मतद्वयम् उपस्थाप्यते। संकेतग्रह विषयकं नैयायिकं मतम्। इत्थं संकेतग्रह विषये अधुनावधि भवतां पुरः वैयाकरण आलंकारिक मीमांसकानां मतं दर्शितम् आलोचितं च। एतन् मतातिरिक्तम् अपि मतं वर्तते तस्योत्थापकाः नैयायिकाः बौद्धाश्च वर्तन्ते। नैयायिक बौद्धमतं सर्वेभ्यः प्राक् प्रदर्शितेभ्यो मतेभ्यः पृथक् एवास्ति। नैयायिकनयेन न केवलं जातौ संकेतग्रहः मंतुं शक्यते न च केवलं व्यक्तौ एव। केवलं व्यक्तौ संकेतग्रह स्वीकारे आनंद व्यभिचाराख्यौ दोषौ उद्भवतः तथा केवलं जातौ संकेतग्रह स्वीकारे शब्देन केवलं जातिरेव उपतिष्ठेत् न च व्यक्तिः। व्यक्तिर्भानं शब्देन भवितुं नार्हति। यदि जातौ संकेतग्रहं मत्वा व्यक्तिर्भानम् आक्षेपेण मन्येत तर्हि तस्य साधबोधे अन्वय एव भवितुं नार्हति। यतो हि सिद्धान्तोऽयं यत् शाब्दी आकांक्षा ही शब्देनैव हि पूर्यते। एतेन सिद्धान्तेन शब्दशक्तेः लक्ष्यः अर्थः एव शाब्दबोधे अन्वेतुं शक्नोति।
अतो नैयायिक मतानुसारं केवलं व्यक्तौ जातौ वा कस्यामपि एकतरस्यां संकेतग्रह मंतुं न शक्यते। अतो न्यायमते व्यक्ताकृति जातिस्तु पदार्थः अर्थात् जातेस्तथा आकृतेः विशिष्ट व्यक्तिः पदार्थो भवति। अमुम् एवाशयं काव्य प्रकाशकारः श्रीमान् मम्मटः तद्वान् इति विलिख्य प्रकटयति। तद्वान् पदस्य अर्थः जातिमान् भवति, अर्थात् जाति विशिष्ट व्यक्तौ संकेतग्रह उचितः इति नैयायिकमतम्। बौद्धमतं संकेतग्रह विषयकानि अनेकानि मतानि भवद्भिः पठितानि अवगतानि च। इदानीं संकेतग्रह विषयम् अन्तिमं मतं यद् हि बौद्धमतं वर्तते तत् उत्थापयति मम्मटः अपोहो वासपदार्थः इति रूपेण। सर्वप्रथमं कोऽयम् अपोह पदार्थः इति जिज्ञासायाम् उच्यते। अपोहो नाम अतद्व्यावृत्तिः अर्थात् तद्भिन्न भिन्नत्व इत्यस्ति। दश घट व्यक्तिषु घटः घट इत्याकार प्रतीतेः कारणं नैयायिकाः घटत्व सामान्यं मन्वते। नैयायिकानां सामान्यम् एको नित्य पदार्थो वर्तते, यतः नित्यत्वे सति अनेक समवेतत्वं सामान्यम् इति सामान्यस्य लक्षणम्। नैयायिकानां मते सामान्यं नित्यं वर्तते, किन्तु बौद्धानां प्रथमः सिद्धान्तः क्षणभङ्गुवादः अस्ति। बौद्धमते समस्ता अपि पदार्थाः क्षणिकाः, अतस्ते बौद्धाः सामान्यमिव किमपि नित्यं पदार्थं न स्वीकुर्वते। सामान्यस्थाने ते अनुगत प्रतीतेः कारणम् अपोहं मन्यन्ते। अपोह शब्दः बौद्ध दर्शनस्य पारिभाषिकः शब्दः, यस्यार्थः अतत् व्यावृत्तिः अर्थात् तद्भिन्न भिन्नत्वं भवति। अर्थात् दश घट व्यक्तिषु या घटः घटः इत्याकार अनुगत प्रतीतिर्जायते तस्याः कारणम् अघट व्यावृत्तिः उताहो घट भिन्नात् जगतः भिन्नोऽस्ति। अतः तस्मिन् घटः घट इति रूपाकार इव प्रतीतिर्जायते। अतो बौद्धमते अपोह एव शब्दस्य अर्थो भवति। इत्थं भवन्तः संकेतग्रह विषयकानि अनेकानि मतानि पठितवन्तः। तानि इमानि: जात्यादिः इत्यनेन उपलक्षितं वैयाकरणं मतं, जातिरेव वा इत्यनेन मीमांसकानां मतं, तद्वान् इत्यनेन नैयायिकानां मतं, अपोह इत्यनेन बौद्धानां मतम्। एतेषु महाभाष्यकारोक्तं चतुष्टयी शब्दानां प्रवृत्तिः यद्मतं वर्तते तदेव मतम् आलङ्कारिकैः काव्यशास्त्रमर्मज्ञैः मन्यते। अन्येषां मतानां समुल्लेखः केवलं गुणदोष रहस्य ज्ञान मात्रार्थमेव न च आदरात् न वा तत् स्वीकारात्। इत्थं भवन्तः संकेतग्रह विषयकं विविधं मतं पठितवन्तः। इदानीम् अभिधानिरूपणं क्रियते। भवन्तः पूर्वस्मिन् पाठे शब्दानां प्रकारं ज्ञातवन्तः आसन् यत् शब्दः त्रिविधो भवति: वाचकः, लाक्षणिकः, व्यञ्जकश्चेति। शब्दानुसारम् अर्थोऽपि त्रिविधः एव। वाचक शब्देन वाच्यार्थः, लाक्षणिक शब्देन लक्ष्यार्थः, व्यञ्जक शब्देन च व्यङ्ग्यार्थः भवति। तथा च मम्मटः क्रमशः एतेषां शब्दप्रकाराणां स्वरूपमपि निर्धारयति। साक्षात् संकेतितं योऽर्थम् अभिधत्ते सः वाचकः। इत्थं वाचकस्य शब्दस्य योऽर्थः सः मुख्यार्थः कथ्यते। अर्थात् पूर्वं ये अर्थप्रकाराः वाच् लक्ष्य व्यङ्ग्यरूपाः प्रोक्ताः मम्मटेन, तेषु यः प्रथमो वाच्यो वर्तते तस्य वाच्य एव मुख्यार्थनाम्ना व्यवदिश्यते। मुखमिव मुख्यः इत्यनेन विग्रहेण शाखादिभ्यो यः मुख्यः सूत्रेण णः इति प्रत्ययेण मुख्य शब्दः निष्पाद्यते। यथा शरीरस्य समस्तेषु अवयवेषु मुख्यं सर्वप्रथमं सर्वैः दृश्यते, प्रथमतया अवभासते वा, तथैव मुख्यार्थोऽपि अर्थात् वाच्यार्थोऽपि सर्वेषु अर्थेषु सर्वप्रथमं भासते, हृदय विषयी भवति इत्यर्थः। अतो वाच्यार्थः मुखमिव साम्यवहनात् मुख्यार्थत्वेन रूपेण समुपगम्यते। अतः तस्य वाच्यार्थस्य मुख्यार्थस्य वा यः बोधकारको व्यापारः सः अभिधा नाम्ना व्यपदिश्यते काव्यतत्त्वमर्मज्ञैः। आचार्यो मम्मटः अभिधास्वरूपम् इत्थं प्रस्तौति: स मुख्योऽर्थस्तत्र मुख्यव्यापारोऽस्याभिधोच्यते। स इति साक्षात् संकेतितः अस्येति शब्दस्य। वाचक शब्द निरूपण प्रसंगे कथितमासीत् साक्षात् संकेतितं योऽर्थम् अभिधत्ते सः वाचकः। अर्थात् संकेतग्रह प्रकारेण यः शब्दः साक्षात् संकेतितम् एव अर्थम् उत्पादयति सः वाचकः। अतः वाचकभूतस्य शब्दस्य योऽर्थः भवति सोऽपि साक्षात् संकेतितः एव। अभिधा निरूपण प्रसंगे मम्मटः कारिकास्थः
स इति पदस्य वृत्ति माध्यमेन साक्षात् संकेतितः एव वक्ति। इत्थं वाचक अर्थयोः तारतम्य मर्यादा रक्षणाय कारिकास्थ अस्य इति पदं कस्य परामर्शकम् इत्याकांक्षायां मम्मटः उज्जघटे शब्दस्य। कथनाभिप्रायोऽयं यत् यस्य वाचकभूतस्य शब्दस्य स्वरूपम् इतः पूर्वं निर्धारितं तस्यैव वाचकभूतशब्दस्य योऽर्थः भवति सः मुख्यार्थः। अस्य मुख्यार्थस्य बोधकारकः शब्दस्य यो व्यापारः सः अभिधापदेन अभिधीयते। इत्थं संकीर्तार्थबोधजनको व्यापारो अभिधा। साहित्यदर्पणकारो विश्वनाथोऽपि मुख्यार्थबोधकजनकव्यापारत्वेन अभिधाम् एव मनुते। वाच्योऽर्थोऽभिधया बोध्यो लक्ष्यो लक्षणया मतः व्यङ्ग्यो व्यञ्जनया ताः स्युः तिस्रः शब्दस्य शक्तयः। अर्थात शब्दस्य तिस्रः शक्तयो भवन्ति। अभिधया वाच्यार्थः बोध्यः, लक्षणया लक्ष्यार्थः, व्यञ्जनया च व्यङ्ग्यार्थः बोध्यः। अतो विश्वनाथोऽपि अभिधया बोध्यमानम् अर्थं मुख्यार्थम् एव मनुते। तस्य मुख्यार्थस्य बोधनपरको यः शब्दः व्यापारः सः अभिधा। तत्र संकेतितार्थस्य बोधनात् अग्रिमा अभिधा इति साहित्यदर्पणकारः विश्वनाथः वदति एव। अभिधीयते बोध्यते अर्थो यया सा अभिधा इति अभिधा पदस्य विग्रहः। अयम् अभिधायाः योगार्थ एव तत्स्वरूपं स्पष्टयति। अर्थबोधिका शक्ति अभिधा कस्य अर्थस्य संकेतितार्थस्य। संकेतितार्थ पदस्य तात्पर्यं सुनिश्चितार्थः इत्यस्ति। यो हि सुनिश्चितार्थः तद विषयक कृत संकेत ग्रह विधिना निर्गच्छति। इत्थम् अभिधायाः प्रकरणं समाप्तम्। इदानीं लक्षणा का नाम लक्षणा वर्तते इति जिज्ञासायां मम्मटः लक्षणास्वरूपं प्रकटयति। भवन्तः एतावता अभिधास्वरूपं ज्ञातवन्तः। इयम् अभिधा मुख्यार्थस्य बोधिका भवति। इदानीं शब्दस्य यः द्वितीयः प्रकारः लाक्षणिकः वर्तते तस्य लाक्षणिक शब्दस्य अर्थः लक्ष्यार्थः कथ्यते। अस्य लक्ष्यार्थस्य बोधकारिका शक्तिर्नाम लक्षणा। मुख्यार्थस्य वाच्यार्थस्य वा बोधिका अभिधा शक्तिर्भवति। सा विधा प्रथमतया स्वार्थं किं वा मुख्यार्थं बोधयति। किन्तु यत्र कुत्रापि मुख्यार्थस्य वाक्यान्तरवर्ती पदानां परस्परम् अन्वये बाधा जायते अथवा विशिष्ट प्रयोजनस्य प्रतिपादनात् मुख्यार्थसम्बद्धस्य कस्यचित् अन्यस्य अर्थस्य प्रतीतिर्भवितुमर्हति स एव अन्यार्थः लक्ष्यार्थो भवति यस्य बोधो लक्षणया जायते। आचार्यो मम्मटः एतामेव लक्षणाख्यां शक्तिम् इत्थं निरूपयति। भवन्तः पश्यन्तु। मुख्यार्थबाधे तज्जोगे रूढितोऽथ प्रयोजनात् अन्योर्थो लक्ष्यते यत्सा लक्षणारोपिता क्रिया। उद्देश्य क्रमानुरोधेन वाचक शब्द निरूपणानन्तरं लाक्षणिक शब्दः निरूपणीयः। तच्च निरूपणं लक्षणा निरूपणाधीनमिति कारणेन मम्मटेन लक्षणा निरूपिता। मुख्यार्थवादे तज्जोगे रूढितः अथवा प्रयोजनात् यया शक्त्या अन्यः अर्थः लक्ष्यते सा आरोपिता क्रिया लक्षणा भवति इति भावः। अर्थात् लक्षणा स्वीकारे हेतुत्रयस्य आवश्यकता भवति। मुख्यार्थवादः तज्जोगः अर्थात् मुख्यार्थेन संबंधः रूढि प्रयोजनान्यतरत्वं वा। प्रस्तुत लक्षण निरूपक कारिकायां यत् पदं वर्तते तस्य द्वाभ्यां प्रकाराभ्यां व्याख्यां कुर्वन्ति टीकाकाराः। तत्र प्रथम व्याख्यानमनुसारं यदिति यया इत्यर्थे लुप्त करणं तृतीयान्तम् अव्ययम्। अर्थात् यत् पदं तृतीयार्थे करणार्थे लोप विधिना निर्मितं तृतीयान्तम् अव्यय पदं वर्तते। एतदनुसारं यया शब्दशक्त्या अन्योर्थो लक्ष्यते सा लक्षणा इत्ययमर्थः। द्वितीय व्याख्यानुसारं यत् पदं क्रिया विशेषणं वर्तते अर्थात् यद् लक्ष्यते यत् प्रतिपाद्यते सा लक्षणा। एतयोः द्वयोः व्याख्यानयोः विशेषतः द्वितीय व्याख्यायां लक्ष्यते इति पदं ऋजन्तात् आख्यातं। ऋजर्थो हेतु व्यापारः हेतुश्च शब्दः इति अन्यात् प्रतिपत्ति हेतु शब्द व्यापारः लक्षणा इत्यर्थः। किन्तु टीकाकाराणाम् इयं व्याख्या अतीव दूरहा क्लिष्टा च। अतः यत् पदं येयार्थे लुप्तकरणं तृतीयान्तम् अव्ययम् एवेति रूपेण स्वीकरणं न्याय्यम्। लक्षणा स्वरूप निरूपणे प्रायः सर्वेषाम् आचार्याणां मतम् एकवत् लक्ष्यते।
सर्वेपि आचार्याः लक्षणायां हेतुत्रयस्यैव आवश्यकतां प्रतिपादयन्ति। तत्र विश्वनाथोऽपि लक्षणायाः स्वरूपं मम्मट तुल्यमेव प्रतिपादयति। यथा मुख्यार्थबाधे तद्युक्तो यान्योऽर्थः प्रतीयते रूढे प्रयोजनात् वासौ लक्षणा शक्तिरर्पिता। अर्थात मुख्यार्थस्य बाधे रूढि प्रयोजन बलात् मुख्यार्थ संयुक्त अन्यार्थ प्रतीति लक्षणा भवति। इयं लक्षणा अर्पिता शक्तिः भवति। अर्थात लक्षणा आरोपित शक्तिः वर्तते, न च अभिधावत स्वाभाविकी शक्तिः। इत्थं विश्वनाथ मते लक्षणायां त्रयो हेतवः अपेक्ष्यन्ते। मुख्यार्थस्य बाधः प्रथमः, द्वितीयश्च मुख्यार्थेन सम्बन्धः, तृतीयश्च हेतुः वर्तते रूढि प्रयोजनान्तरं चेति। इदानीं लक्षणदले यत् हेतुत्रयं प्रदर्शितं काव्यप्रकाशकारेण मम्मटेन तत् क्रमशः उपस्थाप्य विमृश्यते। प्रथमो हेतुर्लक्षणायाः वर्तते मुख्यार्थबाधः। अयं मुख्यार्थबाधो द्वाभ्यां प्रकाराभ्यां प्रसिद्धः। तस्य मुख्यार्थबाधस्य स्वरूपं सर्वप्रथमम् उपस्थापयामि, येन भवतां लक्षणावबोधने काठिन्यं न स्यात्। मुख्यार्थस्य बाधः। अस्य मुख्यार्थबाधस्य व्याख्या प्रकारद्वयेन क्रियते काव्यशास्त्रज्ञैः। प्रायेण आचार्याः मुख्यार्थबाधस्य अर्थम् अन्वयानुपत्तिमिति स्वीकुर्वन्ति। अर्थात गंगायां घोष इत्युदाहरणे गंगा शब्दस्य अर्थः जलप्रवाहो वर्तते, घोष शब्दस्य अर्थः आभीरपल्ली वर्तते, किन्तु गंगायाम् अर्थात जलप्रवाह रूपार्थे अधिकरणे घोष कथं स्थातुं प्रभवति। अर्थात घोषपदस्य गंगापदेन सह अन्वयो न भवितुमर्हति। यतो हि भवद्भिः पूर्वमेव पठितं यत् वाक्यं योग्यताकांक्षा सन्निधियुक्त पदोच्चयेन संपद्यते। अस्मिन् वाक्ये एतासु योग्यता नामकं तत्त्वं नास्ति। यतो हि घोषस्य स्थितिः जलप्रवाहे न संभवति, तस्मात् अन्वयानुपत्तिः अत्र। तथा योग्यताभावात् वह्निना सिञ्चति इति पदसमूहः वाक्यं यथा भवितुं नार्हति, अर्थात् सिंचन क्रियायाः वह्निना इति पदेन अन्वयः न संभवः, तथैव स्थितिः गंगायां घोष इत्यस्मिन् उदाहरणेऽपि वर्तते। यतो हि घोषस्य उपस्थितिः कथमपि जलप्रवाह रूपे अर्थे भवितुं न शक्नोति। अस्मिन् वाक्ये योग्यतायाः अभावः येन अन्वयः न जायते। एतस्याः स्थितिर्नाम मुख्यार्थबाधः। अर्थात गंगापदस्य मुख्यार्थः जलप्रवाह रूपः, घोषपदस्य मुख्यार्थः आभीरपल्ली, किन्तु घोषस्य स्थितिः कथमपि जलप्रवाहे भवितुं नार्हति, अतः मुख्यार्थबाधः। एतद्विपरीतं नागेशभट्टेन परमरघुवंशूषायाम् अन्वयानुपत्ति स्थाने तात्पर्यानुपत्तिमेव लक्षणायाः बीजरूपेण स्वीकुरुते। तन्मते यदि अन्वयानुपत्तिरेव लक्षणायाः बीजं तर्हि काकेभ्यो दधिरक्षताम् इति वाक्यस्य अन्वये न बाधा भावः। यतो हि अन्वयस्तु उपपन्न एव। तथापि कापपदस्य काकेन सह अन्यस्मिन् अपि दद्युपघातके स्वाबिडाली रूपे अर्थे लक्षणा क्रियते। यतो हि वक्तुः काकेभ्यो दधिरक्षताम् इति वक्तव्ये तात्पर्यं केवलं काकेभ्यः एव दधिरक्षणं न, प्रत्युत यद्यद् दद्युपघातकं तेभ्यः सर्वेभ्यः एव दधिरक्षणम्। अतः तात्पर्यानुपत्तिरेव लक्षणायाः बीजं नान्यत् इति भावः। इत्थं भवद्भिः मुख्यार्थबाधः कथं द्विविधतया मन्यते इति ज्ञातम्। तज्जोगः इति हेतुः लक्षणायाः द्वितीयहेतुत्वेन वर्णितः। अत्र तत्पदेन मुख्यार्थः परामर्श्यते। अर्थात् निर्गम्यमान लक्ष्यार्थेन सह मुख्यार्थस्य योगः स्यात्। तद् विना लक्षणा सिद्धान्तो विफलः एव। अर्थात् लक्ष्यार्थस्य मुख्यार्थेन सह अवश्यमेव कोऽपि सम्बन्धः स्यात्। अयं सम्बन्धः योगो वा पञ्चविधः, यथा अविधेयेन सारूप्यात् सामीप्यात् समवायतः वैपरीत्यात् क्रियायोगा लक्षणा पञ्चधा मता। अविधेयेन मुख्यार्थेन वा निम्न प्रकाराः सम्बन्धाः व्याख्यायन्ते। मुख्यार्थेन सह सारूप्य संबंधः, मुख्यार्थेन सह सामीप्य संबंधः, मुख्यार्थेन सह समवाय संबंधः, मुख्यार्थेन सह वैपरीत्य संबंधः, मुख्यार्थेन सह क्रियायोग संबंधः। एतेषु संबंध प्रकारेषु यह सामीप्य संबंधो वर्तते स एव गंगापदस्य घोषपदे वर्तते। अर्थात गंगायां घोषः इत्युच्चारितत्वात् प्रथम हेतुना अन्वयानुपत्ति रूप भूतेन मुख्यार्थबाधो जायते। तदनु गंगायां घोष स्थिति सिद्धये गंगायाः घोषेण सह सामीप्य संबंधः स्थाप्यते, येन गंगायास्तटे घोष इत्याकारको अर्थः निर्गच्छति। सामीप्य संबंध स्वीकारे तटरूपार्थ एव निर्गच्छति नान्यः। यतो हि गंगायाः निकटे यदि किमपि वस्तु
तिष्ठति तर्हि तन्नाम तटमेव। रूढ़ि प्रयोजनं वा। लक्षणायाः उत्थाने सुकृत हेतुषु तृतीयः हेतु रूढ़े प्रयोजनान्यतरः एव न च द्वौ एव। रूढ़िर्नाम प्रसिद्धि परंपरा वा प्रयोजनं नाम मनोभिलाषः अर्थो वा। प्रयोजनम् अनुद्देश्य मन्दोऽपि न प्रवर्तते इति कथितमेव। इदानीं प्रकृतार्थे प्रयोजनं निरूपयामः। यथा गंगायां घोषः इति वाक्यं केनापि वक्त्रा उपस्थापितं तर्हि वाक्यं तु एतादृशं ग्रस्तम् एव। तस्मिन् वाक्ये योग्यतायाः अभावत्वात् अन्वयानुपत्तित्वाच्च अस्य वाक्यस्य प्रयोक्ता न मूर्खः प्रत्युत विद्वान्। तर्हि अत्र केनापि कारणेन भवितव्यमेव, नो चेत् वक्त्रा साक्षात् गंगायास्तटे घोष इत्यपि वक्तुं शक्यमासीत्। तथापि तादृशं गंगायां घोषः इति वाक्यं तेन वक्त्रा प्रोक्तम् अस्ति चेत् प्रयोजन प्रतिपादनेच्छयैव। वक्तुः किं तत्र प्रयोजनम् इति पर्यालोचिते तटे शैत्यपावनत्व धर्म विशेषस्य प्रतीति उपस्थापनमेव। अर्थात् तटे शैत्यपावनत्वस्य प्रतीतिं कारयितुं वक्त्रा तेन तादृशं वाक्यं प्रोक्तमासीत्। इत्थं लक्षणायाः उत्थाने त्रयो हेतयोपेक्ष्यन्ते। मुख्यार्थवादः तज्जोगः रूढ़ि प्रयोजनान्यतर वा। तदन एतेषां हेतूनां सहभावादेव लक्षणोत्थानम्। मुख्यार्थस्य साकांक्षतया स्थिते अथवा अपूर्णतया स्थिते वक्तृबोधव्यादि वैशिष्ट्येन व्यङ्ग्यार्थस्य संभावना जायते। इत्थं लक्ष्यार्थस्य व्यङ्ग्यार्थस्य च मूलम् आधारः वाच्यार्थ एव भवति। अतएव ध्वनिकारेण आनन्दवर्धनाचार्येण स्पष्ट रूपेण प्रावोचि यत् पदार्थज्ञानान्तरं वाक्यार्थस्य प्रतीतिर्जायते तथैव व्यङ्ग्यार्थस्य लक्ष्यार्थस्य च प्रतिपत्तिरपि वाच्यार्थेन सहैव भवति। यथा पदार्थद्वारेण वाक्यार्थः सम्प्रतीयते वाच्यार्थपूर्विका तद्वत् प्रतिपत्तस्य वस्तुनः। अलङ्कारशास्त्रे लक्षणेयं गौणी वृत्तिः अथवा भक्ति रूपेणापि प्रसिद्धा। अत्र भक्ति शब्दः अत्यन्तं महत्वपूर्णः, यतोहि सः लक्षणायाः उपर्युक्त हेतुत्रय रूपिणीं विशेषतां व्युत्पत्तिमात्रेण एव प्रकटयति। आचार्याभिनवगुप्तेन ध्वन्यालोकस्य लोचनटीकायां भक्तिशब्दः व्याख्यातः। भज्यते सेव्यते प्राज्ञेन प्रसिद्धतया उद्घोष्यते इति भक्तिर्धर्मो विधेयेन सारूप्यादिः। तद् आगत भाक्तो लाक्षणिको अर्थ यदाहु अविधेयेन सारूप्यात् सामीप्यात् समवायतः वैपरीत्यात् क्रियायोगा लक्षणा पंचधा मता गुणसमुदाय वृत्तेः शब्दस्य अर्थभागस्तैक्ष्णादिर्भक्तिः। तद् आगतो गौडो अर्थो भाक्तः। भक्तिः प्रतिपाद्ये सामीप्य तैक्ष्णाद्यौ श्रद्धातिशयः तां प्रयोजनत्वेन उद्दिश्य तत् आगतो भाक्त इति गौडो लाक्षणिकश्च। मुख्यस्य वार्थस्य भंगो भक्तिः इत्येवं मुख्यार्थबाध निमित्त प्रयोजनम् इति त्रयसद्भाव उपचार बीजम् इत्युक्तं भवति। इत्थम् अलङ्कारशास्त्रे लक्षणा भक्तिनाम्नापि प्रदर्शिता वर्तते इति भवन्तः पठितवन्तः। इत्थं भवन्तः प्रस्तूयमान पाठेन काव्यशास्त्रस्य अनेकान् विषयान् ज्ञातवन्तः। सर्वप्रथमं संकेतितश्चतुर्भेदो यः ममटेन कथितमासीत् तस्मिन् इतः पूर्ववर्तनी पाठे जात्यादिः यत् पदं वर्तते तस्य व्याख्यानं भवन्तः ज्ञातवन्तः पूर्ववर्तनी पाठे। पुनश्च जातिरेव वा इत्यनेन व्यञ्जितम् आसीत् मीमांसकानां मतं। मीमांसकानां मते सर्वत्र जातिरेव प्रवृत्तिनिमित्तं भवति। जातौ तु जाति भवत्येव, गुणेपि जातिः भवति। जातिर्नाम सामान्यं, गुणेपि जातिः भवति। तथैव यदृच्छा शब्देपि तावत् जातिः भवति, क्रियायामपि जातित्वं सम्पद्यते। इत्थं तावत् पर्यालोचयन्ति मीमांसकाः। तर्हि ममटः क्रमप्राप्तं मीमांसकानां मतमपि पर्यालोचितं, तच्च मम्मटकृत पर्यालोचनं भवद्भिः अवगतं। पुनश्च तद्वान् अपोहो वा तद्वान् इत्यनेन नैयायिकानां मतं वर्तते। नैयायिकाः संकेतग्रहं कथं कुर्वन्ति इत्यपि भवन्तः ज्ञातवन्तः। अपोहो वा इत्युक्त्वा ममटः बौद्धमतं स्मरति। बौद्धमतं कीदृशं वर्तते संकेतग्रह विषये इत्यपि भवन्तः ज्ञातवन्तः। तदनु भवन्तः अभिधायाः लक्षणं जानन्ति। अभिधा लक्षणं ज्ञात्वा भवन्तः लक्षणायाः
लक्षणं जानन्ति लक्षणायाः लक्षणं वर्तते मुख्यार्थबाधो तज्जोगे रूढितोऽथ प्रयोजनात् अन्योर्थो लक्ष्यते यत्सा लक्षणारोपिता क्रिया इति पर्यन्तं भवन्तः तावत् पाठं पठितवन्तः अवगतवन्तः। नमस्काराः।